शिवानन्दलहरी ऐङ्कार श्रीङ्कार रगस्ययुक्त श्रीङ्कार गूढार्थमहाविभूत्या ओङ्कार मर्म प्रतिपादिनीभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् कलाभ्याम् गूढालङ्कृत शशिकलाभ्याम् निजतपः फलाभ्याम् भक्तेषु प्रकटितफलाभ्याम् भवतु मे शिवाभ्यामस्तोक त्रिभुवन शिवाभ्याम् हृदि पुनः भवाभ्यामानन्द स्फुरदनुभवाभ्याम् न तिर्यम् गलन्ती शम्भो त्वच्चरित सरित किल्बिषरजो दलन्ती गोकुल्या तरणिषु पतन्ति विजयता दिशन्ति संसार भ्रमण परितापोपशमनम् वसन्ति मच्चेतो हृदभुवि शिवानन्दलहरी त्रयीवेद्यम् हृद्यम् त्रिपुरहरमाद्यम् त्रिनयनम् जटाभारोदारम् जलदुरगहारम् मृगधरम् महादेवम् देवम् मयि सदय भावम् पशुपतिम् चिदालम्बम् साम्बम् शिवमतिविडम्बम् हृदि भजे सहस्रम् वर्तन्ते जगति विबुधा क्षुद्रफलदा न मन्ये स्वप्ने वा तदनुसरणम् तत्कृतफलम् हरिब्रह्मादीनामपि निकटभाजामसुलभम् स्थिरम् याचे शम्भो शिव तव पदाम्बोजभजनम् स्मृतौ शास्त्रे वैद्ये शकुनकविता मानपणितौ पुराणे मन्त्रे वा श्रुतिनटनास्येष्वचतुरः कथम् राज्ञाम् प्रीतिः भवति मयि कोऽहम् पशुपते पशुम् माम् सर्वज्ञ प्रथित कृपया पालय विभो घटो वा मृत्पिण्डोऽप्यणुभ्रपित धूमोऽग्निरचलः पटो वा तन्तुर्वा परिहरति किम् घोरशमनम् वृथा कण्ठक्षोभम् वहसि तरसा तर्कवचसा पताम्बोजम् शम्भो भज परमसौख्यम् रजसुधीः मनस्ते पादाब्जे निवसतु वच स्तोत्रपणितो करौ चाव्यर्चायाम् श्रुतिरपि कथा कर्णनविदौ ततद्ध्याने बुद्धिः नयनयुगलम् मूर्तिविभवे परग्रन्थाङ्कैर्वा परमशिव जाने परमतर यथा बुद्धिसुप्तो रजतमिति काचात्मनि मणिः जले पैष्टे क्षीरम् भवति मृगतृष्णासु सलिलम् तथा देवभ्रान्त्या भजति भवदन्यम् जडजनो भवादेवेशम् स्वा मनसि च नमत्वा पशुपते गभीरे कासारे विशति विजने घोरविपिने विशाले शैले च भ्रमति कुसुमार्ते जडमती समर्प्यैकम् चेतः सरसि जमुमानाथ भवते सुखेनावस्थातुम् जनैः न जानाति किमहो नरत्वम् देवत्वम् जगवनमृगत्वम् अशकता पशुत्वम् कीटत्वम् भवद्विहगत्वादिजननम् सदा तत्पादाब्ज स्मरण परमानन्दलहरी विकारासक्तम् चेत् हृदयमिह किम् तेन वपुषा
वटुर्वा गेही वा यतिरपि जटी वा तदितरो नरो वा यः कश्चित् भवतु भव किम् तेन भवति यदीयम् हृत्पद्मम् यदि भवदीनम् पशुपते तदीयस्त्वम् शम्भो भवसि भवभारम् तदगसि गुहायाम् गेहे वा बहिरपि वने वा दृशिकरे जले वा वन्नो वा वसतु वसते किम् वद फलम् सदा यस्यैवान्तः करणमपि शम्भो तव पदे स्थितम् चेद्योगोऽसौ स च परमयोगी स च सुखी असारे संसारे निजभजन दूरे जडधिया भ्रमन्तम् मामन्दम् परमकृपया पातुमुचितम् मदन्यः को दीनः तव कृपण रक्षाति निपुणः त्वदन्यः को वा मे त्रिजगति शरण्यः पशुपते प्रभुत्वम् दीनानाम् खलु परमबन्धुः पशुपते प्रमुख्योगम् तेषामपि किमुत बन्धुत्व मनयो त्वयैव चन्तव्या शिवमदपराधाश्च सकला प्रयत्ना कर्तव्यम् मदवनमियम् बन्धुसरणिः उपेक्षा नो चेत् किन्नगरसि भवद्ध्यानविमुखा दुराशा भूयिष्ठाम् विधिलिपिमशक्तो यदि भवा शिरस्तद्वैदात्रम् न खलु सुवृत्तम् पशुपते कथम् वा निर्यत्नम् करनकमुखेनैव स्फुलितम् विलिञ्चित् दीर्घायुः भवतु भवता तत्परशिरः चतुष्कम् संरक्ष्यम् सकल भुवि दैन्यम् लिखितवान् विचारः को वा माम् विशत कृपया पाति शिवते कटाक्ष व्यापारः स्वयमपि च दीनावनपरः कलाद्वा पुण्यानाम् मयि करुणया वा त्वयि विभो प्रसन्नेऽपि स्वामिन् भवदमलपादाब्जयुगलम् कथम् पश्येयम् माम् स्थगयति नमः सम्भ्रमजुषाम् निलिम्पानाम् श्रेणी निज कनकमाणिक्यमकुटैः त्वमेको लोकानाम् परमफलदो दिव्यपदवीम् वहन्तस्त्वन्मूलाम् पुनरपि भजन्ते हरिमुखाः कियद्वा दाक्षिण्यम् तव शिवमदाशा च कियती कदा वा मद्रक्षाम् वदसि करुणापूरितदृशा दुराशा भूयिष्ठे दुरधिपदृगद्वारघटके दुरन्ते संसारे दुरितनिलये दुःखजनके मदायातम् किम् न व्यपनयति कस्योपकृतये वदेयम् प्रीतिश्चेत् तव शिव कृतार्थात् खलु अयम् सदा मोहाटव्याम् सरति युवतीनाम् कुचगिरौ नटत्याशाका पठति झटिति स्वैरमभितः कपालिम् भिक्षो मे हृदय कपिमत्यन्तचपलम् दृढम् भक्त्या बद्ध्वा शिव भवदीनम् कुरु विभो धृतिस्तम्भाधाराम् दृढगुणनिबद्धाम् सगमनाम् विचित्राम् पद्माढ्याम् प्रतिदिवस सन्मार्गघटिताम्
स्मरारे मच्चेतः पुटपटकुटीम् प्राप्य विशदा जय स्वामिन् सख्या तग शिवगणैः सेवित विभो प्रलोमाद्यैरर्तारणपरतन्त्रोदनिगृहे प्रवेशोद्यक्तः सन् भ्रमति बहुधा तस्करपते इमम् चेदच्चोरम् कथमिगसये शङ्कर विभो तवादीनम् कृत्वा अयि निरपराधे कुरु कृपा करोमि त्वत्पूजाम् सपदि सुपदो मे भव विभो विदित्वम् विष्णुत्वम् दिशसि खलु तस्याफलमिति पुनश्च त्वाम् द्रष्टुम् दिवि भुवि वगन् पक्षिमृगता अदृष्ट्वा तच्चेदम् कथमिग सखे शङ्कर विभो कदा वा कैलासे कनकमणिसौधे सगगणैः वसन् शम्भोरग्रे स्फुटघटितमूर्धाञ्चलिपुट विभो साम्ब स्वामिन् परमशिव पाहीति निगदन् विधातॄणाम् कल्पान् क्षणमिव विनेष्यामि सुखतः स वै ब्रह्मादीनाम् जय जय वचोभिर्नियमिनाम् गणानाम् केलाभिः पदकलमहीक्षस्य ककुदीः स्थितम् नीलग्रीवम् त्रिनयनमुमाश्लिष्टवपुषम् कदा त्वाम् पश्येयम् करधृतमृगम् कण्ठपरशुम् कदा त्वाम् दृष्ट्वा गिरिश तव मव्याघ्रियुगलम् गृहीत्वा हस्ताभ्याम् शिरसि नयने वक्षसि वगन् समाश्लिष्टाग्राय स्फुटजलजगन्धान् परिमलान् अलभ्याम् ब्रह्माद्यैः मुदमनुभविष्यामि हृदये करस्ते हेमाद्रौ गिरिशनिकटस्थे धनपतौ गृहस्थे स्वर्भुजामरसुरभिचिन्तामणिगणे स्थिरस्थे शीतांशौ शरणयुगलस्थे किल शुभे किमर्थम् दास्येऽहम् भवतु भवदर्थम् मम मनः सारुभ्यम् तव पूजने शिवमहादेवेति सङ्कीर्तने सामीव्यम् शिवभक्तिसूर्यजनता साङ्गत्य सम्भाषणे सालोक्यम् च चराचरात्मकतनु ज्ञाने भवानीपते सायुज्यम् मम सिद्धमत्र भवति स्वामिन् कृतार्थोऽस्म्यहम् त्वत्पादाम्बुजमर्चयामि परमम् त्वाम् चिन्तयाम्यन्वरम् स्वामीशम् शरणम् व्रजामि वचसा त्वामेव याचे विभो वीक्षाम् मे दिशसाचुषीम् सकरुणाम् दिव्यैस्थिरम् प्रार्थिताम् शम्भो लोकगुरो बदीय मनस सौख्योपदेशम् कुरु वस्त्रोद्धूतमिदो सहस्रकरता पुष्पार्चने विष्णुता गन्धे गन्धवगात्मन्नान्नपचने बर्हिर्मुखाध्यक्षता पात्रे काञ्चन गर्भतास्ति मयि चेत् बालेन्दुचूडामणे शुश्रूषाम् करवाणि ते पशुपते स्वामिन् त्रिलोकी गुरो नालम् वा परमोपकारकमिदम् स्वेकम् पशूनाम् पते पश्यन् कुक्षिगतान् चराचरगणान् बाह्यस्थितान् रक्षितुम् सर्वामर्त्यपलायनौषधमति ज्वालाकरम् भीकरम् निक्षिप्त
सकलामरातिभयद स्वेन कथं वा त्वया दृष्ट किं सकरे धृतकरतले किं पक्वजम्बूफलम् जिह्वायां निगितश्च सिद्धकुटिका वाकण्ठदेशे मृतः किं ते नीलमणे विभूषणमयम् शम्भो महात्मन् वद नालं वा सकृदेव देव भवतः सेवानतिर्वानुतिः पूजा वा स्मरणम् कदा श्रवणमप्यालोकनम् मातृशाम् स्वामिन्नस्थिरदेवतानुशरणायासेन किं लभ्यते का वा मुक्तिरितः कुतो भवति चेत् किं प्रार्थनीयम् तदा किं ब्रूमस्तवसागसम् पशुपते कस्यास्ति शम्भो भव धैर्यम् च दृढमात्मनः स्थितिरियम् चान्यै कथम् लभ्यते पश्यद्देवगणम् त्रसन्मुनिगणम् नश्यत्प्रपञ्चम् लयम् पश्यन्निर्भय एक विकरत्यानन्दसान्द्रो भवान् योगक्षेमदुरन्दरस्य सकल श्रेयपदोद्योगिनो दृष्टादृष्टमतोपदेशकृतिनो बाह्यान्तरव्यापिनः सर्वज्ञस्य दयाकरस्य भवतः किं वेदितव्यम् मया शम्भो त्वम् परमान्तरङ्ग इति मे चित्तस्मराम्यन्वगम् भक्तो भक्तिगुणावृते मुदमृता पूर्णे प्रसन्ने मनः कुम्भे साम्बतवाङ्घ्रिपल्लवयुगम् संस्थाप्य संवित्फलम् सत्त्वम् मन्त्रमुदीरयन् निज शरीराकारशुद्धिम् वगन् पुण्यागम् प्रकटीकरोमि रुचिरम् कल्याणमापादयन् आम्नायाबुधिमादरेण सुमन सङ्गासमुद्यन्मनो मन्तानम् दृढभक्तिरज्जुसहितम् कृत्वा मतित्वा ततः सोमम् कल्पतरुम् सुपर्वसुरभिम् चिन्तामणिम् धीमता नित्यानन्दसुधाम् निरन्तररमा सौभाग्यमातन्वते प्राक्पुण्याचलमार्गदर्शितसुधा मूर्तिप्रसन्नः शिवः सोमः सद्गुणसेवितो मृगधर पूर्णस्तमो मोचकः शेषपुष्करलक्षितो भवति चेत् आनन्दपातो निधिः प्रागल्भ्येन विजृम्भते सुमनसाम् वृत्तिस्तदा जायते धर्मो मे चतुरङ्ग्रिकः सुचरितः पापम् विनाशम् गतम् कामक्रोधमदादयो विगलिता कालासुखाविष्कृता ज्ञानानन्दमंसदि सुपलिता कैवल्यनाथे सदा मान्ये मानसपुण्डरीकनगरे राजावतंसे स्थिते दीयन्त्रेण वचो घटेन कविता कुल्योपकुल्याक्रमैः आनीतैश्च सदा शिवस्य चरिताम्बोराशि दिव्यामृतैः कृत्येदारयुता च भक्तिकलमा साफल्यमातन्वते दुर्भिक्षान्मम सेवकस्य भगवन् विद्वेषभीतिः कुतः पापोत्पातविमोचनाय रुचिरैश्वर्याय मृत्युञ्जय
स्तोत्रध्याननदे प्रदक्षिणमुखपर्यालोकनाकर्णने जिह्वा चित्तशिरोऽङ्घ्रिहस्तनयन श्रोत्रैरगम् प्रार्थितो मामाज्ञापय तन्निरूपय मुगु मामेव चः गाम्भीर्यम् परिकापदम् घनधृतिः प्राकारमुद्यद्गुणः सोमश्चाप्तफलम् गणेन्द्रियचयो द्वाराणि देहे स्थितः विद्यावस्तु समृद्धिरित्यखिल सामग्री समेते सदा दुर्गादिप्रियदेव मामकमनो दुर्गे निवासम् कुरु मा गच्छत्समितस्ततो गिरिशभो मय्येव वासम् कुरु स्वामिन्नादिकिरात मामकमन कान्तारसीमान्तरे वर्तन्ते बहुशो मृगा मदजुषो आचर्यमोगादय तान् गत्वा मृगया विनोदरुचिता लाभम् स सम्प्राप्स्यसि करलग्नमृगाकरीन्द्रभङ्गो गणशार्दूलविकण्डनोत्तजन्तुः गिरिशो विशदाकृतिश्च ते तत्कुहरे पञ्चमुखोऽस्ति मे कुतोऽपि दण्डश्चाकिशिकान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्यापादिनि खेदभेदिनि सुधा सारैः फलैर्दीपिते चेतपक्षिशिखामणे त्यजवृता संसारमन्यैरलम् नित्यम् शङ्करपादपद्मयुगली ईडे विहारम् कुरु आकीर्णेन कराजिकान्तिविभवैः उद्यत्सुधा वैभवैः आदौ तेऽपि च पद्मरागललिते हंसव्रजैराश्रिते नित्यम् भक्तिवधू गणैश्च रगसि स्वेच्छाविहारम् कुरु स्थित्वा मानसराजहंस गिरिजा नाथाङ्घ्रिसौधान्तरे सम्बुद्ध्यानवसन्तसङ्गिरिहृदा रामे जगीर्णच्छदा स्रस्ता भक्तिलताच्छडा विलसिताः पुण्यप्रवालश्रिता दीप्यन्ते गुणकोरका जपवत पुष्पाणि सद्वासना ज्ञानानन्दसुधामरन्दलहरी संवित्फलाभ्युन्नतिः नित्यानन्दरसालयम् पुरमुनि स्वान्ताम्बुजाताश्रयम् स्वच्छम् तद्विजसेवितम् कलुषकृत् तद्वासनाविष्कृतम् सम्बुद्ध्यान सरोवरम् व्रजमनो हंसावतम् संस्थिरम् किम् शूद्राश्रय पल्वल भ्रमण सञ्जात श्रमम् प्राप्स्यसि आनन्दामृतपूरितारपदम् ओजालवालोद्यतः स्थैर्योपघ्नमुपेत्य भक्तिलतिका शाकोपशाखान्विता उच्चैर्मानसकायमानपटलीम् आक्रम्य निष्कल्मषा नित्याभीष्टबलप्रदा भवतु मे तत्कर्म संवर्धिता सन्ध्यारम्भ विजृम्भितम् श्रुतिशिरस्थानान्तराधिष्ठितम् सप्रेम भ्रमराभिराममसकृत् तद्वासनाशोभितम् भोगीन्द्राभरणम् समस्तसुमन पूज्यम् गुणाविष्कृतम् सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गम् शिवालिङ्गितम् भृङ्गीचा नटनोत्कटकरि
श्रीमदग्राही पुरन्माधवाह्लादो नादयुतो मवासितव पञ्चेषु नादृतः सत्कष्टन्सु मनोवनेषु स पुनः साक्षान्मदीये मनो राजीवे भ्रमरादिपो विगरताम् श्रीशैलवासी विभुः कारुण्यामृतवर्षिणम् जनविपत् ग्रीष्मच्चिदाकर्मटम् विद्यासस्य फलोदयाय सुमनः संसेव्यमिच्छाकृतिम् धृत्यद्भक्तमयूरमद्रिनिलयम् सञ्चज्जटामण्डलम् शम्भो वाञ्छति नीलकन्धर सदा स्वाम्ये मनश्चातकः आकाशेन चिकीतमस्तपणिनाम् नेत्राकलापीनदानुग्राही प्रणवोपदेशनिनदैः केकीतियो गीयते श्यामाम् शैलसमुद्भवाम् घनरुचिम् दृष्ट्वा नटम् तम् मुदा वेदान्तोपवने विगाररसिकम् तम् नीलकण्ठम् भजे सन्ध्याधर्म दिनात्ययो हरिकरा गातप्रभूतानक द्वानो वारिदगर्जितम् दिविशदाम् सृष्टिश्चडा चञ्चला भक्तानाम् परितोषभाषविदति वृष्टिर्मयूरी शिवा यस्मिन्नुज्ज्वलताण्डवम् विजयते तम् नीलकण्ठम् भजे आज्ञायामित तेजसे श्रुतिपदैर्वेद्याय साध्यायते विद्यानन्दमयात्मने त्रिजगदः संरक्षणोद्योगिने ज्ञेयाय योगिभिः सुरगणैः ज्ञेयाय मायाविने सम्यक् ताण्डव सम्भ्रमाय जटिने तेयम् नतिशम्भवे नित्याय त्रिगुणात्मने पुरजिते कात्यायनी श्रेयसे सत्यायादिकुटुम्बिने मुनिमन प्रत्यक्षचिन्मूर्तये मायासृष्टजगत्त्रयाय सकलाम् नायासञ्चारिणे सायम् ताण्डव सम्भ्रमाय जटिने तेयम् नतिशम्भवे नित्यम् सोदरपोषणाय सकलानुद्दिश्य वित्ताशया यत्तम् पर्यटनम् करोमि भवतः सेवाम् न जाने विभो मज्जन्मान्तरपुण्यपाकबलतः त्वम् सर्वान्तर श्रेष्ठस्येव गितेन वा पशुपदे ते रक्षणीयोऽस्म्यहम् एको वारिजबान्धवाचिति नभो व्याप्तम् नमो मण्डलम् वेत्त्वालोचनगोचरोऽपि भवति त्वाम् कोटिसूर्यप्रभा वेद्यः किन्न भवस्य वो घनतरम् कीदृग्मवेन्मत्तमः तत्सर्वम् व्यपनीय मे पशुपते साक्षात् प्रसन्नो भव अन्तःपद्मवनम् समिच्छति यथा नीलाम्बुदम् चातकः कोगनद प्रियम् प्रतिदिनम् चन्द्रम् चकोरस्तथा चेतो वाञ्छति मामकम् पशुपते चिन्मार्गमृग्यम् विभो गौरीनाथ भवत्पदाब्जयुगलम् कैवल्यसौख्यप्रदम् रोदस्तोयघृतः श्रमेण पदिगच्छायाम् तरोरिष्टितः भीतः स्वस्थगृहम् गृहः समतिर्दीनः प्रभुम् धार्मिकम् दीपम् सन्तमसाकुलश्च शिखिनम् शीतावृतत्वम् तथा चेतः सर्वभयापकम् रजसुखम् शम्भो पदाम्बोरुहाम्
अङ्कोलम् निजबीजसन्ततिदयत् कान्तोपगम् सूचिका साधीनैज विभुम् लताचितिरुगम् सिन्धुः सरिद्वल्लभम् प्राप्नोति गयता तथा पशुपते पादारविन्दद्वयम् चेतो वृत्तिरुपेत्य तिष्ठति सदा सा भक्तिरित्युच्यते।